ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदयविश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चारि श्रीकृष्णाख्यं परं महः ध्यात्वा गोवर्धनसुधीस्तनुते न्यायबोधिनीम्। तत्र शब्दपरिच्छेदे स्मः। तत्र लक्षणात्रैविध्यमाद्र ततारभ्य इतः परं वक्तव्यमस्ति। तत्र लक्षणाद्विविधा गौणी मुख्या चेति इत्युक्तं। तत्र गौणी नाम लक्षणा का इत्यपि समाप्तम्। इदानीं मुख्या लक्षणा त्रिविधा इति प्रभृति पठनीयमस्ति। तत्र मुख्या मुख्या त्रिविधा जहल्लक्षणा अजहल्लक्षणा जहदजहल्लक्षणा चेति इति उच्यते। नाम जहल्लक्षणा अजहल्लक्षणा जहदजहल्लक्षणा इति। तत्र जह जहत् नाम त्यजति इति आशयः। जहाति नाम ओहाक्त्यागे इत्यस्मात् धातोः निष्पन्नमिदम्। तथा च त्यजति इत्यर्थः। अजहत् नाम न त्यजति। जहद अजहत नाम त्यजति न त्यजति इति तत्र अर्थः लभ्यते। नाम त्यजति नाम किं त्यजति किं न त्यजति किं त्यजति किं न त्यजति इति एवं रीत्या तत्र ज्ञातव्यमस्ति। ततः प्राक् एकम् अत्र अवगन्तव्यमस्ति। शक्यः लक्ष्यः नाम पदार्थः यतः वृत्तिः द्विविधा शक्तिलक्षणान्यतररूपा शक्तिलक्षणारूपा द्विविधा वृत्तिः। तत्र शक्यः एकः पदार्थः लक्ष्यः अपरः पदार्थो भवति। एवञ्च शक्यपदार्थे विद्यमानः धर्मः शक्यतावच्छेदकः धर्मः भवति। अन्यूनातिरिक्तः धर्मः इत्युच्यते। नाम केन रूपेण शक्यः पदार्थः भासते सह पदार्थ तद्रूपं यदस्ति तत् शक्यतावच्छेदकम्। येन रूपेण लक्ष्यपदार्थः भासते तद्रूपं लक्ष्यतावच्छेदकम्। यथा घटशब्दस्य घटः शक्यः पदार्थः केन रूपेण घटत्वेन रूपेण, न तु द्रव्यत्वेन रूपेण घटः तत्र वा शक्यः, किन्तु घटत्वेन रूपेण घटः, अतः घटत्वं शक्यतावच्छेदकम्। एवं अन्यत्र क्वचित् लक्षणां स्वीकुर्मः। गङ्गायां घोषः इत्यत्र गङ्गा शब्दस्य तीरे लक्षणा इति उच्यते, अग्रे आगच्छति। तर्हि तत्र केन रूपेण तीरं तत्र पदार्थः इत्युक्तौ लक्ष्यपदार्थः इत्युक्तौ तीरत्वेन रूपेण, तथा च शक्यतावच्छेदकेन रूपेण शक्यः पदार्थः भासते, लक्ष्यतावच्छेदकेन रूपेण लक्ष्यपदार्थः भासते इति। अत्र इदं लक्ष्यतावच्छेदकं शक्यतावच्छेदमिति ज्ञानम् अत्यन्तम् आवश्यकम् एतस्य अवगमार्थम्। तत्र जहल्लक्षणा अजहल्लक्षणा जहदजहल्लक्षणा चेति। तत्र आदौ प्रथमा भवति जहल्लक्षणा। लक्ष्यतावच्छेदकरूपेण लक्ष्यमात्रबोधप्रयोजिका लक्षणा जहल्लक्षणा। नाम लक्ष्यतावच्छेदकेन रूपेण लक्ष्यः एव पदार्थः भासते एवकारेण, तर्हि कः पदार्थः न भासते इत्यागच्छति, शक्यपदार्थः न भासते। तथा च क्वचित् शक्यपदार्थोऽपि लक्ष्यपदार्थेन न पदार्थत्वेन भासते इति अनेन ज्ञायते। एवञ्च लक्ष्यतावच्छेदकेन रूपेण लक्ष्यमात्रबोधप्रयोजिका या लक्षणा सा जहल्लक्षणा। जहति, किं जहति तर्हि शक्यपदार्थं जहति इत्यर्थः। यथा गङ्गायां घोषः इति। घोषः नाम ग्रामविशेषः, नाम मत्स्यकाराणां ग्रामः घोषः इत्युच्यते। एवं गङ्गायां घोषः इति प्रयोगः प्रामाणिकः। अयं प्रयोगः गङ्गा नाम का किम् इत्युक्तौ नदी, गङ्गा नाम प्रसिद्धा नदी। तर्हि गङ्गायाम् इति सप्तमी तत्र श्रूयते। सप्तम्याः अधिकरणत्वम् अर्थः। अधिकरणं नाम किम्, आधारः भवेत्। किं कदापि गङ्गा नदी आधारः भवितुमर्हति वा घोषस्य नाम ग्रामस्य इति चेत् न सम्भवति। किमर्थं, प्रवाहः भवति नद्याम्। एवञ्च तादृशप्रवाहात्मकनद्याः तत्र प्रवहत्याः नद्याः तत्र न भवति आधारत्वं। तर्हि किन्तु प्रामाणिकप्रयोगस्तु विद्यते। अतः अत्र साक्षात् यथाश्रुतार्थः नैव घटते, गङ्गायाम् इति नैव घटते।
अतः अत्र गङ्गाशब्दस्य गङ्गातीरे लक्षणः नाम गङ्गानद्याः तीरे क्वचित् ग्रामः अस्ति इति बुबोधैषयाः किं तत्र गङ्गायाम् इति शब्दः प्रयुक्तः। तथा च गङ्गाशब्दस्य गङ्गातीरे लक्षणः। तर्हि गङ्गाशब्दस्य शकीयः अपदार्थः कः प्रकृते? गङ्गानदी अथवा प्रवाहः। शक्यसम्बन्धः, तस्य सम्बन्धः तीरे अस्ति वा न वा? गङ्गानदी सम्बद्धमेव भवति तीरम् इत्यतः गङ्गानदी गङ्गासम्बन्धः तथा च शक्यसम्बन्धः तीरे अस्ति। एवञ्च तीरमात्र बोधः तत्र भवति। गङ्गायां घोषः इत्यत्र गङ्गातीरे घोषः नाम ग्रामः, तीरे ग्रामः इति अन्ततो गत्वा तत्र बोधः अभिप्रेतः। तर्हि अत्र किं जातं पश्यन्तु, तत्र तीरम् इति लक्ष्यतावच्छेदकं तदपि केन रूपेण भासते? तीरत्वेन रूपेण भासते। तर्हि तीरत्वं लक्ष्यतावच्छेदकं, ते लक्ष्यतावच्छेदकेन रूपेण तीरं लक्ष्यपदार्थः भासते। अत्र गङ्गायाः भानं नास्ति, नाभिप्रेतं। तर्हि लक्ष्यमात्रबोधः अत्र भवति लक्ष्यतावच्छेदकेन रूपेण इत्यतः गङ्गायां घोषः इत्यत्र गङ्गा शब्दस्य तीरमात्रे या लक्षणा विद्यते सा जहल्लक्षणा भवति। तथा च उच्यते यथा गङ्गायां घोषः इत्यत्र गङ्गापदशक्य प्रवाह सम्बन्धस्य, प्रवाहः इति स्वीकृतः, प्रवाह सम्बन्धस्य तीरे सत्वात् तादृश शक्य संबंध रूप लक्षणा ज्ञानात् गंगादिपदोत्तर पदार्थ पदात् तीरोपस्थिति, गंगादिपदात् तीरोपस्थितिः इति लक्ष्यतावच्छेदक इति इत्यतः जहल्लक्षणा नाम इयं भवति। अजहल्लक्षणा नाम किम् इत्युक्तौ शक्यपदार्थं न त्यजति, नाम शक्यपदार्थस्यापि बोधो भवति, किन्तु अपि शब्देन किं ज्ञायते? अन्येषामपि बोधः भवति, किन्तु एतेषां बोधः कथम् इत्युक्तौ लक्ष्यतावच्छेदकेनैव रूपेण, तत्र शक्यतावच्छेदकस्य भानं नास्ति तदेव उच्यते। लक्ष्यतावच्छेदकरूपेण लक्ष्य शक्य उभय बोध प्रयोजिका लक्षणा अजहल्लक्षणा। लक्ष्यतावच्छेदकेन रूपेण शक्य लक्ष्योभयबोध प्रयोजिका। तर्हि अत्र किं ज्ञायते? लक्ष्यतावच्छेदकेनैव रूपेण शक्यस्य पदार्थस्य लक्ष्यस्यापि पदार्थस्य भानं भवति। अतः अजहल्लक्षणा इति तस्य संज्ञा। यथा कथम् इत्येतत् काकेभ्यो दधि रक्ष्यताम्, दधि रक्ष्यताम् इति। तत्र दधि क्वचित् स्थापितं, तत्र कस्यचित् पार्श्वस्थ पुरुषाय बोध्यते भोः काकेभ्यः दधि रक्ष्यताम् इति। तर्हि भवान् तत्र पश्यतु, अन्यत् किमपि आगत्य जीवविशेषः आगत्य तन्न स्पृशेत्, तेन तस्य भोजनयोग्यत्वं नश्यति इति। तर्हि अत्र काकेभ्यः इति उक्तं। किं काकेभ्यः एव दधि रक्ष्यताम् इति इत्यत्र काकेभ्यः एव रक्ष्यताम् इत्याशयो वा? नाम काकः आगच्छति चेदेव तस्य वारणं करोतु, अन्यः मार्जालो वा बिडालः वा कुक्कुटः वा अन्यत् किमपि आगच्छति चेत् तस्य वारणं मा करोतु इति तत्र न अभिप्रायः। काकेभ्यः इत्यनेन ये ये दध्युपघातुकाः, नाम दध्नः भोजनयोग्यत्वनाशकाः, भोजनयोग्यत्वनाशकाः ये ये जीवविशेषाः सन्ति तेभ्यः सर्वेभ्यः अपि दधि रक्ष्यताम् इति तत्र अभिप्रायः। तर्हि अत्र काकशब्देन केषां बोधः अभिप्रेतः? काकबिडालकुक्कुटादीनां बोधः। किन्तु तत्र लक्ष्यतावच्च तर्हि शक्यः भवति काकः, काकशब्दस्य शक्यपदार्थः काकः एव। तत्सम्बन्धः कुत्र? बिडालकुक्कुटादिषु विद्यते। केन रूपेण कथं सम्बन्धः? एते सर्वेपि दध्युपघातुकाः इति उच्यन्ते। तर्हि दध्युपघातुकत्वम् इति अयं धर्मः लक्ष्यतावच्छेदकः। तथा च दध्युपघातुकत्वेन रूपेण शक्यकाक काकादि लक्ष्य बिडालकुक्कुटादीनामपि अत्र बोधो भवति इति अत्र विशेषः। तदेवोच्यते यथा काकेभ्यो दधि रक्ष्यताम् इत्यत्र काकपदस्य दध्युपघातुके लक्षणा, दध्युपघातुके लक्षणा, दध्युपघातुकाः एव तत्र शक्यसम्बद्धाः।
लक्षण लक्ष्यतावच्छेदकं किं दध्युपघातुकत्वं तेन रूपेण दध्युपघातुकत्वेन रूपेण दध्युपघातुकानां काक बिडाल कुक्कुटादीनां शक्यानां लक्ष्याणां च पदार्थानां सर्वेषां बोधात् इदं तत्र भवति अजहल्लक्षणा न जहति शक्यपदार्थं न जहति इति ज्ञायते। तर्हि अत्र इदम् अजहल्लक्षणायाः निरूपणं जातम्। अन्तिमं यदस्ति जहदजहल्लक्षणा इति। अत्र कश्चन विशेषः जहति न जहति कुत्र शक्यतावच्छेदकं जहति व्यक्तिं न जहति। नाम कुत्र शक्तिः इत्युक्तौ शक्तिः कुत्र स्वीक्रियते इति चेत् जात्याकृतिव्यक्तयः पदार्थः इति तत्र सूत्रं विद्यते। व्यक्त्याकृतिजातयः इति वा न्यायसूत्रं विद्यते। तदाधारेण शक्तिः जातौ व्यक्तौ आकृतौ च त्रिषु अपि स्वीक्रियते इति ज्ञायते। जातिः नाम किमित्युक्तौ सामान्यं जातिः इति पूर्वं ज्ञातं तदेव। तत्र व्यक्तिः नाम जात्याश्रयः व्यक्तिः भवति। आकृतिः नाम अवयवसंस्थानविशेषः इति उच्यते। तथा च यत्र शक्यतावच्छेदकं परित्यज्य प्रायः शक्यतावच्छेदकं यत्र जातिः सम्भवति तत्र जातिरेव शक्यतावच्छेदिका भवति। यथा घटत्वादिकं तदेव शक्यतावच्छेदकं तत्रापि शक्तिरस्ति इति प्रायः अभिप्रायः। तत्र नास्ति इत्यपि पक्षः अस्ति किन्तु तदिदानीं नापेक्षते अस्माकं। तथा च शक्यतावच्छेदकं भवति किञ्चित् तत् त्यक्त्वा यदवशिष्टा व्यक्तिः अस्ति तन्मात्रस्य बोधः यत्र भवति तत्र जहदजहल्लक्षणा इत्युच्यते। अत्र तु उदाहरणं स्वीक्रियते अखण्डबोधार्थकं तत्त्वमसि इत्यादि वाक्यम्। तथा च शक्यतावच्छेदकपरित्यागेन व्यक्तिमात्र प्रयोजकबोधप्रयोजिका जहदजहल्लक्षणा यथा तत्त्वमसि इत्यत्र सर्वज्ञत्वकिञ्चिज्ञत्वपरित्यागेन व्यक्तिमात्रबोधनात् जहदजहल्लक्षणा इयञ्च लक्षणा जीवब्रह्मणोरैक्यं ब्रुवतां वेदान्तिनां सिद्धान्तरीत्या। तथा च वेदान्तिनां सिद्धान्ते कथमस्ति इत्युक्तौ कानिचन वाक्यानि अखण्डार्थं बोधयन्ति। कानि तानि इत्युक्तौ तत्त्वमसि अहं ब्रह्म जीवब्रह्मणोः ऐक्यं यानि वाक्यानि येषां वाक्यानां जीवब्रह्मणोरैक्ये एव तात्पर्यमस्ति तत्र कथं भवति इत्युक्तौ शुद्धब्रह्मबोधकं वाक्यम् इति तस्य आशयः। अखण्डार्थबोधकं नाम तत्र केवलं ब्रह्मणः एव विषयत्वम् अन्येषां विषयत्वं न सम्भवति इति उच्यते। तत्त्वमसि इति वाक्यं स्वीक्रियते चेत् तत् त्वम् असि इत्यत्र तत् इति शब्देन ईश्वरः अभिप्रेतः त्वम् इत्यनेन जीवः अभिप्रेतः। तर्हि ईश्वरस्य कथं प्रायः ज्ञानम् इत्युक्तौ सर्वज्ञत्वेन ईश्वरः सर्वज्ञः ईश्वरः किञ्चिज्ञः जीवः। तर्हि सर्वज्ञत्वेन रूपेण सर्वज्ञः किञ्चिज्ञत्वेन रूपेण किञ्चिज्ञश्च तत्त्वं पदार्थयोः शक्यौ पदयोः शक्यौ पदार्थौ। तत्र इदानीं तत् सर्वज्ञत्वम् एवं किञ्चिज्ञत्वम् इति धर्मद्वयस्यापि परित्यागः भवति। तर्हि सर्वज्ञत्वं यदि किञ्चिज्ञत्वं च नास्ति चेत् तर्हि जीवेश्वरयोः तत्र किमपि नास्ति। किमर्थम् इत्युक्तौ वेदान्तिनां मतानुसारेण सदेकमेव सौम्येदमग्रासीत् इत्यादि श्रुतिभ्यः अवगम्यते यत् एकमेव ब्रह्म अस्ति इति ज्ञायते। जीवः वा भवतु ईश्वरो वा भवतु तत्र अयं भेदस्तु औपाधिकः भेदः इत्युच्यते। एवञ्च तत्र जीवः इति वास्तविकः ईश्वरापेक्षया न भिन्नः ईश्वरोऽपि वस्तुगत्या ब्रह्म एव तत्र अभिप्रेतम्। यदि उपाधीनां तिरस्कारः क्रियते उभयोः तर्हि उभयोः अपि ब्रह्मरूपत्वमेव अस्ति एकमेव तदपि भिन्नं भिन्नं ब्रह्मरूपत्वम् इति तत्रापि नाभिप्रायः एकमेव ब्रह्म अस्ति इत्युच्यते। तर्हि तत्र सर्वज्ञत्वं किञ्चिज्ञत्वम् इति यदस्ति इदं द्वयमपि शक्यतावच्छेदकं खलु तस्य परित्यागः क्रियते। तर्हि अवशिष्टं किं ब्रह्मैव तत्र अवशिष्टं। तर्हि व्यक्तिमात्रं नाम ब्रह्म इत्यर्थः। ब्रह्म भवति तत्र व्यक्तिः। तथा च ब्रह्मणः एव तत्र बोधः अभिप्रेतः। शक्यतावच्छेदकपरित्यागेन व्यक्तिमात्रबोधः तत्र व्यक्तिमात्र इत्यनेन अन्येषां बोधो न भवति इति मात्रशब्देन ज्ञायते।
तर्हि शुद्धब्रह्मणः एव तत्र बोधो भवति इति ज्ञायते। शक्यता यथा तत्त्वमसि इत्यादि इत्यत्र सर्वज्ञत्व किञ्चिज्ञत्व परित्यागेन व्यक्तिमात्रबोधनात् जहति न जहति च। किं जहति? शक्यताविच्छेदकं जहति, न जहति किम्? अवशिष्टं व्यक्तिमात्रं न जहति इत्यतः इयं लक्षणा भवति जहदजहल्लक्षणा रूपा इति। तर्हि इदानीं लक्षणायाः अपि द्विविधायाः अपि लक्षणायाः तत्र निरूपणं जातम्। इतः परं मूलमनुसृत्य एतावत्पर्यन्तं पदज्ञानमपेक्षते, शक्तिज्ञानसहकारेण पदार्थोपस्थितिरपेक्षते, तदनन्तरं च शाब्दबोधो जायते इति ज्ञातम्। किन्तु एतदर्थं तत्र अन्यान्यपि शाब्दबोध उत्पत्तौ न केवलं पदज्ञानं, शक्तिज्ञानं, पदार्थोपस्थितिरेव, अपि तु अन्येषामपि तत्र अपेक्षा विद्यते। तानि कानि इत्युक्तौ आकाङ्क्षा योग्यतासन्निधिश्च वाक्यार्थज्ञानहेतुः इत्यनेन आकाङ्क्षाज्ञानं, योग्यताज्ञानं, सन्निधिज्ञानम् इति वाक्यार्थज्ञानहेतुः इति उच्यते। तत्र केवलम् आकाङ्क्षा न, किन्तु आकाङ्क्षाज्ञानमिति सर्वत्र ज्ञानस्यैव तत्र कारणत्वम् अत्र अस्ति। तर्हि आकाङ्क्षा नाम का इत्युक्तौ पदस्य पदान्तरव्यतिरेकप्रयुक्त अन्वय अननुभावकत्वम् आकाङ्क्षा इत्युच्यते। तदेव उच्यते आकाङ्क्षा आकाङ्क्षेति। आकाङ्क्षाज्ञानं योग्यताज्ञानं सान्निध्यज्ञानं च शाब्दबोधे हेतुरित्यर्थः। आकाङ्क्षानुर्वक्तिपदस्येति तथा च पदस्य पदान्तरव्यतिरेकप्रयुक्तः यः अन्वय अननु प्रयुक्त अन्वय अननुभावकत्वं, प्रयुक्तं यत् अन्वयाननुभावकत्वं तदेव आकाङ्क्षा। नाम किमपि नास्ति, द्वयोः पदयोः नाम मध्ये एकस्य पदस्य अभावे यदि शाब्दबोधो न स्यात् तर्हि द्वयोः पदयोः अपि मध्ये विद्यमानः सम्बन्धः भवति आकाङ्क्षा नाम। यथा उच्यते यत्पदस्य इत्यर्थः, पदस्य तथा च यत्पदस्य अव्यवहितोत्तरत्वादि संबंधेन यत्पदप्रकारक ज्ञान व्यतिरेक प्रयुक्तः हि यादृश शाब्दबोधाभावः तादृश शाब्दबोधे तत्पदस्य तादृश संबंधेन तत्पदवत्वम् आकाङ्क्षा। नाम यथा तदपि उच्यते घटम् इत्यादि स्थले घटम् आनय इत्युक्तं, तर्हि तत्र न्यायरीत्या पदद्वयमस्ति। घटम् इत्यत्रैव पदद्वयं। किमर्थं? शक्तं पदमत्र, न तु सुप्तिङन्तं पदमिति। तथा च घटं नाम घट इति एकं पदम्, अम् इति विभक्तिः अपि पदमित्येव उच्यते। किमर्थं? तत्रापि तस्यापि शक्तिरस्ति इत्यतः। तथा च इदानीं घट अम् इति अवस्थायां घट अम् इत्यनयोः पदयोः अव्यवहितोत्तरत्वं न घटाव्यवहितोत्तरम् अम्पदम् अम्पदाव्यवहितपूर्वं घटपदम् इति यदा एवं रीत्या एव तत्पदद्वयमप्यस्ति तदैव घटीयं कर्मत्वम् इत्याकारक शाब्दबोधो जायते। घट इति अद्योक्तम् अम् इति नास्ति तत्र चेत् तत्र न भवति। अतः अत्र अव्यवहितोत्तरत्वम् अव्यवहितपूर्वत्वं यथा योग्यं तत्र तयोर्मध्ये सम्बन्धः। तथा च घट इति पदस्य उत्तरम् अव्यवहितोत्तरत्व संबंधेन यदि अम्पदं नास्ति तर्हि घटपदम् अव्यवहितोत्तरत्व अम्पदम् अव्यवहितपूर्वत्व संबंधेन घटपदेन सह सम्बद्धम्। घटपदञ्च घटपदञ्च अव्यवहितोत्तरत्व संबंधेन अम्पदेन सह सम्बद्धम्। अम्पदञ्च अव्यवहितपूर्वत्व संबंधेन घटपदेन सह सम्बद्धम्। यदि अनयोः पदयोर्मध्ये एकस्य पदस्य अभावः, पदस्य अभावो नाम पदज्ञानं नास्ति, किम्? अव्यवहितोत्तरत्व संबंधेन अम्पद ज्ञानं यदि न स्यात् तर्हि घटपदात् तत्र घटीयं कर्मत्वम् इत्याकारक शाब्दबोधो न जायते। इदमपि अस्ति तत्र कार्यं किं? घटीयं कर्मत्वम् इत्याकारक शाब्दबोधः। तादृश शाब्दबोधे अनयोः पदयोः अनेन संबंधेन संबंधः अपेक्षते। अव्यवहितोत्तरत्व संबंधेन वा अव्यवहितपूर्वत्व संबंधेन वा अनयोः पदयोः ज्ञानम् अपेक्षते। यदि तद् ज्ञानं न स्यात् तर्हि शाब्दबोधो न भवति इत्यतः तयोः पदयोर्मध्ये तत्र आकाङ्क्षा अस्ति इत्युच्यते। यथा घटमित्यादि स्थले घटम् इत्यादि स्थले इति स्वीकर्तव्यम्। अव्यवहितोत्तरत्वादि पदेन संबंधेन अम्पदं घटपदवत् इति ज्ञानम् अपेक्षते।
अम्पदम् स्वाव्यवहितोत्तरत्व संबंधेन घटपदवत् स्वशब्देन घटपदस्य ग्रहणं स्वाव्यवहितोत्तरत्व संबंधेन घटपदवत् इत्याकारक पद विशेष्यक घट अम्पद विशेष्यक घटपद प्रकारक ज्ञान सत्वे एव घटीयं कर्मत्वम् इति बोधो जायते। अम् घटः इति अस्ति चेत् तथा शाब्दबोधो जायते वा? घटीयं कर्मत्वम् इति न भवति। अम् घट इति विपरीतोच्चारणे तु तादृशज्ञानाभावात् नाम अव्यवहितोत्तरत्वसम्बन्धेन अम्पदं घटपदवत् इत्याकारकज्ञानं नास्ति इत्यतः तादृशज्ञानाभावात् तादृशशाब्दबोधो न जायते। अतः तादृश आकांक्षा ज्ञानं शाब्दबोधे तादृश शाब्दबोधे कारणं घटीयं कर्मत्वम् इत्याकारक शाब्दबोधे अम्पदं घटपदवत् अव्यवहितोत्तरत्व संपदे संबंधेन अम्पदं घटपदवत् इत्याकारक ज्ञानं तत्र कारणं भवति इति इयमेव आकांक्षा नाम शाब्दबोधे कारणं जातम्। अनन्तरं किमस्ति? योग्यता। योग्यता नाम अर्थाबाधो योग्यता अर्थ अबाधः योग्यता अर्थस्य अबाधः भवति तत्र योग्यता इति। शाब्दबोधे कारणं योग्यतां निरूपयति अर्थाबाधेति बाध अभावः बाधाभावः योग्यः नाम बाधाभावः नाम किं? पदार्थयोर्मध्ये सम्बन्धः बाधितश्चेत् तत्र योग्यता नास्ति इत्यर्थः। यथा अग्निना सिञ्चति सिञ्चति इत्यस्य अर्थः कः? सेकः सेककरणं नाम तत्र जलेन सिञ्चति इति समीचीनं वस्तुगत्या। जलेन सिञ्चति किं तस्य आर्द्रीकरोति इति वक्तुं शक्यते अर्थः। तर्हि अग्निना सिञ्चति इति तथा प्रयोगः सम्भवति वा इत्युक्तौ न सम्भवति। किमर्थम्? अग्निना सिञ्चति इत्यत्र सेककरणत्वम् अग्निना इति अस्ति खलु तृतीया विभक्तिः तृतीयायाः करणत्वम् अपि अर्थः करणत्वे करणार्थे तृतीया प्रयुज्यते करणत्वं सेककरणत्वम् अत्र अग्नौ न सम्भवति तर्हि अर्थः बाधितः तत्र जलधर्मस्य कस्य सेककरणत्वस्य जलधर्मस्य जले विद्यमानः सः धर्मः तस्य अग्नौ बाधात् तस्य वह्नौ बाधकनिश्चयसत्वात् सेककरणत्वं जले एव सम्भवति अग्नौ न सम्भवति इति बाधनिश्चयसत्वात् निश्चयात् सत्वात् न तादृशवाक्यात् शाब्दबोधः तथा च अग्निना सिञ्चति इत्यस्माद् वाक्यात् शाब्दबोधो न जायते इति ज्ञायते। इदमेव जलेन सिञ्चति इत्यत्र तु सेककरणत्वं जले अस्ति इत्यतः तत्र अर्थ अबाधरूपयोग्यता अस्ति इत्यतः तज्ज्ञानात् तत्र शाब्दबोधो भवति इति संक्षेपेण। अनन्तरं सन्निधिः पदानाम् अविलम्बेनोच्चारणं सन्निधिः पदानाम् अविलम्बेनोच्चारणं सन्निधिः। इति अद्य मया घटमिति प्रयुक्तं परस्मिन् दिने आनय इति प्रयुक्तम् इति चेत् तत् सम्यक् नास्ति। अतः किमर्थं तत् नैव स्मर्यते तत् नैव श्रूयते इति आशयः। अनन्तरं यदि ज्ञानमिति अन्ततो सान्निध्यज्ञानमित्युक्तम् अतः सान्निध्यज्ञानम् अस्ति चेत् शक्यते वास्तविकसान्निध्याभावेऽपि सान्निध्यज्ञानसत्त्वे तु शाब्दबोधो जायते किन्तु अत्रोच्यते सान्निध्यं नास्ति सान्निध्यज्ञानमपि नास्ति इत्यस्मिन् पक्षे तावत् अत्र शाब्दबोधो न भवति। अद्य घटमिति ज्ञानं परस्मिन् दिने आनयेति ज्ञानम् इति चेत् घटीयं कर्मत्वम् इति शाब्दबोधस्तु न भवति। घटकर्मत्वं घटनिष्ठं कर्मत्वम् आनयनम् इत्यादि शाब्दबोधो भवेन्नाम किन्तु घटकर्मकानयनम् इत्याकारक शाब्दबोधस्तु न भवति यदि विलम्बेन प्रहरे प्रहरे नाम कालविशेषः प्रहरः नाम तत्र यदि तथा प्रयुज्यते चेत् विलम्बेन उच्चारणे सति तज्ज्ञान सान्निध्यज्ञानाभावात् तत्र शाब्दबोधो न जायते। पदानाम् इति जातम् इदमेव उच्चारणं तदुच्यते आकाङ्क्षादिरहितं वाक्यं न प्रमाणं यथा गौरश्वः पुरुषो हस्ति इति वाक्यं न प्रमाणम् आकाङ्क्षा विरहात् केवलं गौरश्वो हस्ति इत्युक्तं तेन तत्र किमपि शाब्दबोधो तत्र नैव जायते आकाङ्क्षा नास्ति। एवम् अग्निना सिञ्चति इति वाक्यं न प्रमाणं योग्यता विरहात् तत्पूर्वोक्तम् प्रहरे प्रहरे असहोच्चरितानि गामानयेत्यादि पदानि न प्रमाणं सान्निध्याभावात्। तथा च प्रहरे प्रहरे प्रायः अर्धदिनात्मकः कालः प्रहरः इत्युच्यते तत्र तथा प्रयुक्तं चेत् उच्चारितानि एतानि गामानय इत्यादीनि वा पदानि न प्रमाणं सान्निध्याभावात् उच्यते तदेव।
आकांक्षादिरहितं वाक्यं शाब्दबोध अजनकमित्युदाहरयति उदाहरति यथा गौरश्व इति आकांक्षा विरहात् अश्वपदे अव्यवहितोत्तरत्वसम्बन्धेन गोपदवत्वरूप आकांक्षा विरहात् इत्यर्थः तदेव नाम गोपदं विना अव्यवहितोत्तरत्वसम्बन्धेन गोपदं विना केवल अश्वपदेन शाब्दबोधो न भवति इति नास्ति स्वयं भवति तत्र यथा घट अम्पदयोरस्ति तथा किमपि अत्र नास्ति इत्याशयः योग्यता विरह वाक्यम् उदाहरति अग्निना सिञ्चति इति अग्निना तत् स्पष्टमेव सान्निध्य रहित वाक्यम् उदाहरति प्रहरे प्रहरे इति असहोच्चरितानि नाम विलम्बेनोच्चरितानि पदानि न प्रमाणम् किमर्थं न शाब्दबोधजनकं किमर्थ उच्यते तद् जातं तदनन्तरं वाक्यं द्विविधं वाक्यन्तु पदसमूहः इत्युक्तं तदुत्तरं प्रक्रान्तं सर्वमपि निरूपितम् इदानीं वाक्यं द्विविधं वैदिकं लौकिकं चेति वैदिकमीश्वरोक्तत्वात् सर्वमपि प्रमाणं लौकिकं तु आप्तवाक्यं प्रमाणम् अन्यद प्रमाणं वाक्यार्थज्ञानं शाब्दज्ञानं तत्करणं शब्दः एवं यथार्थानुभवो निरूपितः वैदिकं लौकिकम् इति द्वेधा विभज्य उक्तं वैदिकं नाम वेदः एव आर्षयः वेदवाक्यं तत्तु सर्वमपि प्रमाणं तत्र अप्रामाण्य शङ्कापि न सम्भवति इत्याशयः किमर्थं नैयायिकानां मते वेदः ईश्वरोच्चरितः इत्यतः ईश्वरोक्तत्वात् तत् सर्वमपि प्रमाणमेव लौकिकं तु आप्तवाक्यं प्रमाणम् इति उच्यते अन्यद प्रमाणम् अनाप्तोच्चरितं वाक्यं न प्रमाणम् तथा च वाक्यार्थज्ञानं नाम किं यः वाक्यार्थः इति उच्यते प्रमा तत् शाब्दज्ञानं शाब्दबोधः एव वाक्यार्थज्ञानं तत्करणं किं प्रमाणं किं वाक्यार्थज्ञाने इत्युक्तौ तत्करणं शब्दः इति यद्यप्युक्तम् उक्तं पूर्वोक्तरीत्या अत्रापि शब्दज्ञानमेव तथा च ज्ञानमेव अत्र करणम् वाक्यं विभजते वैदिकमित्यादिना वैदिकं वेदवाक्यमित्यर्थः इदमुपलक्षणं वेदमूलस्मृत्यादीन्यपि ग्राह्याणि न केवलं वेदवाक्यं वैदिकमिति किन्तु वेदमूलकत्वात् स्मृति श्रुति स्मृति पुराण ऐतिहासानामपि अनेनैव नाम अस्मिन्नेव अस्यामेव कोटौ तेषामपि निवेशः इति उच्यते वेदमूल स्मृत्यादीन्यपि ग्राह्याणि लौकिकं नाम वेदवाक्यभिन्नमित्यर्थः तथा च एतावता अयथार्थानुभवः इति पूर्वं प्रत्यक्षखण्डे प्रत्यक्षपरिच्छेदे यदारब्धं तस्य इदानीम् उपसंहारः क्रियते एवं यथार्थानुभवो निरूपितः यथार्थ अनुभवस्य निरूपणम् एतावत्पर्यन्तम् अस्ति प्रत्यक्षप्रभृति शाब्दबोधनिरूपणपर्यन्तं यथार्थज्ञानस्य निरूपणम् तदुत्तरमस्ति परिशिष्टपरिच्छेद अनेन शब्दपरिच्छेदस्य परिसमाप्तिः परिशिष्टमिति उच्यते इतः परं तत् अग्रिमव्याख्याने भविष्यति प्रायः व्याख्यानद्वये अथवा अत्यधिकं व्याख्यानत्रये न्यायबोधिनी समाप्यते पुनः आगामि स्थिरवासरे 4 मेलिष्यामः नमस्कारः।